ओम मनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु ठञधिकारप्रकरणस्य आर्ह्यप्रकरणमिति अवान्तरप्रकरणस्य तत्र 12 पाठं गतपाठं पठितवन्तः। अस्य पाठस्य तत्र आरम्भे अस्माभिः संख्यायाः संज्ञासङ्घसूत्राध्ययनेषु इति सूत्रगतः विचारः कृतः। यद्यपि विगतपाठे एव अस्य आरम्भः कृतः आसीत्, परन्तु तत्र परिमाणिनि प्रत्ययोदाहरणं यतः आरब्धं ततः अस्माभिः विगतपाठे अस्य पठनं कृतं। तदेव पञ्च एव पञ्चकाः शकुनयः इत्यत्र स्वार्थे प्रत्ययः विहितः कन् इति। परिमाणिनि तु पञ्चपरिमाणम् येषाम् इति वा इति अस्मिन् विग्रहे अपि पञ्चकाः शकुनयः इति प्रयोगः भवति इति अस्माभिः तत्र दृष्टं। ततः सङ्घे उदाहरणं पञ्चकः इति दृष्टं। पञ्चत्वम् अस्य सङ्घस्य परिमाणम् इति तस्य अर्थः भवति। सूत्रे अष्टकं पाणिनीयम् इति उदाहरणम् अस्माभिः दृष्टम्। ततश्च सङ्घशब्दस्य प्राणिसमूहे रूढत्वात् सूत्रं पृथगुपात्तम् इति उक्तम्। सङ्घशब्दस्तु प्राणिनां समूहाय एव उपयुज्यते, अत्र तु सूत्राणां समूहविषये चर्चा वर्तते इति कृत्वा सूत्रशब्दः पार्थक्येन प्रकृते तत्र निर्दिष्टः इति भावः। पृथक् उपात्तं, पृथक् गृहीतम् इति। पञ्चकम् अध्ययनम् इति उदाहरणं तत्र अस्माभिः अध्ययनार्थे अग्रिमं दृष्टम्। ततश्च वार्तिकं किञ्चन पठितं, स्तोमेडविधिः इति। तत्र 15 मन्त्राः परिमाणम् अस्य 15 स्तोमः इति उदाहरणं साधितम्। एवमेव 17 स्तोमः इत्यपि उदाहरणान्तरम् अस्माभिः साधितं। किञ्च तत्र 21 स्तोमः इत्यपि 21 मन्त्राः परिमाणम् अस्य 21 स्तोमः इत्यपि तत्र उदाहरणं दृष्टम्। डप्रत्यये सति, नाम स्तोमेडविधिः इत्यनेन डप्रत्ययः खलु विहितः। डप्रत्यये तिलोपः भवति, तिविंशतेर्डिति इत्यनेन सूत्रेण, अतः तस्य डित्करणं कृतम्। स्तोमशब्दस्य विषये तत्र उक्तं ग्रन्थकारेण, सोमयागेषु छन्दोगैः क्रियमाणा पृष्ठादिसंज्ञका स्तुतिः स्तोमः भवति। अस्य च विषये व्याख्यात्रापि मीमांसकग्रन्थेषु स्तोमशब्दस्य कथं निर्वचनं कृतं तदपि अस्माभिः तत्र विस्तरेण दृष्टम्। तदनन्तरम् अस्माभिः अग्रिमं सूत्रं पठितं, पङ्क्तिविंशतित्रिंशत्चत्वारिंशत्पञ्चाशत्षष्टिसप्तत्यशीतिनवतिशतम् इति। तत्र एते रूढिशब्दाः निपात्यन्ते इति सूत्रार्थः दृष्टः। तत्र प्रतिशब्दं पङ्क्तिविंशति इत्यादि प्रतिशब्दम् अपि तत्र किं किं निपात्यते इति अपि तत्र महाभाष्यग्रन्थे तत्तत् शब्दे यद्यद् निपातितं वर्तते तद् यद् विवरणम् उक्तं वर्तते तस्य विवरणस्य व्याख्यात्रा विस्तरेण तत्र कथनं कृतं तच्च अस्माभिः पठितम्। तदनन्तरं पञ्चदशदौ वर्गे वा इति सूत्रम् अस्माभिः पठितम्। अत्रापि शब्दद्वयं निपात्यते, पञ्चत् इति दशत् इति च। तत्र पञ्चपरिमाणम् अस्य पञ्चदवर्गः इति उदाहरणम् अस्माभिः पठितं। दशपरिमाणम् अस्य दशद्वर्गः इति च अपरम् उदाहरणं दशत् इति अस्माभिः साधितं। पक्षे तत्र वाग्रहणसामर्थ्यात् पक्षः अपि तत्र भवति इति कृत्वा पक्षे कन् एव भवति। तत्र
पञ्चपरिमाणम् अस्ति पञ्चकः, अपि च दशपरिमाणम् अस्ति दशकः इति इमानि अपि रूपाणि भवन्ति। तदनन्तरं 34 संज्ञायां डण् इति उदाहरणम् अपि अस्माभिः तत्र पठितं। तत्र 30 परिमाणम् येषां ब्राह्मणानाम् इति 30 ब्राह्मणानि इति उदाहरणानि दृष्टानि। नाम तदेव तत्र संज्ञायां गम्यमानायां ब्राह्मणे अर्थे 30 शब्दात् 40 शब्दात् च डण् इति प्रत्ययः भवति। तस्य डित्करणस्य प्रयोजनं तु टेः लोपः भवति इत्यपि अस्माभिः तत्र दृष्टम्। एवञ्च 40 अध्यायाः परिमाणं येषां ब्राह्मणानाम् इति 40 ब्राह्मणानि इति अपि तत्र उदाहरणम् अस्माभिः दृष्टम् इति एतावान् विषयः अस्माभिः गते पाठे पठितः। अयञ्च आर्हीयप्रकरणस्य 12 पाठः अस्माकं सम्पन्नः। अधुना तावत् वयं तद्धितेषु ठञधिकारे आर्हीयप्रकरणस्य 13 पाठस्य आरम्भं कुर्मः। समीचीनम्। तत्र सर्वादौ अस्माभिः सूत्रं यत् पठनीयं वर्तते तद् भवति एवं तदर्हति इति। तत्र तदर्हति इत्यस्मिन् सूत्रे पदविभागम् आदौ जानीयामः। तद् अत्र 2 पदे स्तः। तद् इति एकं पदं भवति, अर्हति इति अपरं क्रियापदं भवति। प्रकृतसूत्रं प्रति तत्र तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा एते अधिकाराः अनुवर्तन्ते। समीचीनं। ततः परं प्रकृते एकः विषयः अत्र इतोपि अवधेयः। तत् इति प्रथमं यत् पदं वर्तते खलु, तत्पदं तत्र द्वितीयान्तं वर्तते। द्वितीयाविभक्तेः एकवचनान्तं तत्पदं भवति इत्यत्रापि अस्माभिः अवधानं कर्तव्यं। समीचीनम्। इदानीं व्याख्यातारम् अनुसरामः। सः किम् अस्ति कथयन् इति। कथयति अर्हति इत्यस्य, नाम तदेव कञ्चन विशेषं कथयन् अस्ति। सूत्रार्थस्तु यद्यपि मूले उक्तः वर्तते तमपि द्रक्ष्यामः। तं सूत्रार्थमपि वयं द्रक्ष्यामः। तत्र किं कथयति इति चेत् अर्हति इत्यस्य योग्यः भवति इत्यर्थे अकर्मकत्वात् तदिति द्वितीया न स्यात्। अर्हति इत्यस्य कः अर्थः वर्तते? योग्यः भवति इति अर्थः वर्तते। अर्थात् अयं धातुः अकर्मकः वर्तते। अकर्मकः अस्ति इति कृत्वा तर्हि तत् अर्हति। तत् इति द्वितीयान्तता कथम् अस्य पदस्य स्यात्? द्विवचने इदं रूपम् इदं पदं वा न स्यात्। एवं खलु? न स्यात्। इष्यते तु द्वितीयान्तादेव प्रत्ययः। प्रकृते तु द्वितीयान्तादेव प्रत्ययः इष्यते। कुतः? यतः लक्ष्यस्य अनुरोधः तथा वर्तते। लक्ष्यं नाम उदाहरणानाम् अनुरोधस्तथा वर्तते। सम्यक् अग्रे कथयति। तत्राह लब्धुम् इति मूले पश्यन्तु। तत्र लब्धुं योग्यः भवति इत्यर्थे लब्धुम् इति यदा अर्थः क्रियते तदा तु तत्र क्लेशः एव न भवति। एतादृश अर्थकरणेन सकर्मकत्वं स्वतः एव तत्र उपपन्नं भवति। धातूनाम् अनेकार्थत्वं भवत्येव खलु। अतः कथयति लब्धुम् इत्यर्थे
लब्धुं योग्यः भवति इत्यर्थे द्वितीयान्तात् ठयादयः स्युः। द्वितीयान्तात् शब्दात् ठयादयः प्रत्ययाः भवन्ति, नाम औत्सर्गिकठञ् अपि च यतः विहितम् अन्ये च प्रत्ययाः तत्र भवन्ति इति भावः। सम्यक्। ततः किं कथयति, उदाहरणं ददाति। श्वैतच्छत्रिक इति आर्हियष्ठक् इति मूले पश्यन्तु। श्वेतच्छत्रम् अर्हति, श्वेतच्चैतं छत्रञ्च, एवं खलु वयम् अत्र कर्मधारयं विशेष्य विशेषणकर्मधारयम् अवगन्तुं शक्नुमः, एवं किल। अतः श्वेतच्छत्रम् अर्हति इति श्वैतच्छत्रिकम् इत्युक्तं। तर्हि श्वेतच्छत्र इति द्वितीयान्तात् शब्दात् तत्र अस्माभिः आर्हियष्ठक्, नाम आर्हादगो पुच्छसङ्ख्या परिमाणाठक्, आर्हियष्ठक् अत्र विधीयते। श्वेतच्छत्र ठक्, ठकः ककारस्य इति संज्ञा भवति, ठकारस्य इकादेशः भवति। श्वेतच्छत्र इक, यस्येति नैव किति चैत्यनेन आदिवृद्धिः भवति, एकारस्य ऐकारः भवति। श्वैतच्छत्रिका नैव, श्वैतच्छत्र इक, पुनः यस्येति चैत्यनेन अलोपः भवति। श्वैतच्छत्र इक, श्वैतच्छत्रिका। तदनन्तरं तत्र सुप्रत्ययः सस्यरूपे विसर्गे सति श्वैतच्छत्रिकः इति रूपं सिद्धं भवति। सम्यक्। एवमेव अन्यान् अपि शब्दान् वयम् अत्र स्वीकर्तुं शक्नुमः, यथा यथं प्रत्ययान् तत्र आर्ह्यान् विधातुं शक्नुमः। समीचीनं। ततः अग्रे अत्र अस्मिन् सूत्रे तावानेव विशेषः वर्तते। अग्रिमं सूत्रम् अधुना अत्र अस्माभिः पठनीयं वर्तते। तच्च भवति एवं। छेदादिभ्यो नित्यम् इति। तत्र सूत्रे द्वे पदे स्तः। छेदादिभ्यः इति एकं पदं भवति, पञ्चमी विभक्तेः एकवचनान्तम् इदं पदं भवति। सम्यक्। ततः परं तत्र नित्यम् इति प्रथमान्तं भवति। सम्यक्। प्रकृते तदर्हति इति समग्रमपि सूत्रमनुवर्तते, तस्य पदद्वयमपि इत्यर्थः। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति इमे च अधिकाराः अत्र लभ्यन्ते। सम्यक्। किं कथयति व्याख्याता, पश्यन्तु। आभीक्ष्ण्यमिति अग्रे कथयति, पौनःपुण्यमित्यर्थः। सम्यक्। तत्र कथयति मूले, आभीक्ष्ण्यं, नित्यम् आभीक्ष्ण्यं, नाम नित्यम् इत्यस्य अर्थः कः? आभीक्ष्ण्यम् इत्यर्थः, नाम सूत्रे नित्यग्रहणं कृतं वर्तते खलु, तस्य अर्थः आभीक्ष्ण्यम् इति भवति। आभीक्ष्ण्यम् इत्यस्य को अर्थः? पौनःपुण्यम्, अर्थात् पुनः पुनः इति अर्थः भवति आभीक्ष्ण्यम्। आभीक्ष्ण्यम् इत्यस्य आभीक्ष्ण्यं। सम्यक्। अतः तद् नित्यमित्यस्य अर्थं बोधयित्वा ततः परं तत्र सूत्रार्थं कथयति व्याख्याता। पश्यन्तु किं, तन्नित्यम् अर्हति इत्यर्थे, नाम तत् पुनः पुनः अर्हति, लब्धुं योग्यः भवति इत्यर्थे द्वितीयान्तेभ्यः छेदादिभ्यः, छेदादयः के? छेदादिगणे पठिताः शब्दाः अपि द्रष्टव्याः। आदौ सूत्रार्थं शृणुमः। छेदादिभ्यः यथा विहितं प्रत्ययः स्यात् इत्यर्थः। सम्यक्। छेदादिगणे शब्दाः एवं सन्ति। छेद, भेद, द्रोह, दोह, नर्ति, नर्त, कर्ष, तीर्थ, संप्रयोग, विप्रयोग, प्रयोग, विप्रकर्ष, प्रेषण, संप्रश्न, विप्रश्न,
विकर्ष प्रकर्ष विरागविरङ्गञ्च इति एकं गणसूत्रमपि अत्र वर्तते। तद् कौमुदीकारेणापि पठिष्यते, तद्विषये अपि चर्चा अग्रे करिष्यते। समीचीनं। ततः तत्र उदाह्रियते। किमस्ति उदाहरणं? तद्द्रष्टव्यं। छेदं नित्यम् अर्हति छैदिको वेतसः इत्यस्ति उदाहरणम्। छेदं नित्यम् अर्हति इति अस्मिन् अर्थे तत्र छेद इत्यस्मात् शब्दात् तदेव आर्हात् इति ठक् कथयति व्याख्याता। आर्हादो पुच्छसङ्ख्यापरिमाणात् ठक् इत्यनेन ठक् प्रत्ययः भवति। अतः छेद तत्र ठ इकादेशः आदिवृद्धि छैद इक दकारोत्तरवर्तिनः अकारस्य लोपः छैदिक। समीचीनं। ततः तत्र सुप्रत्ययः सस्यऋत्विसर्गे सति छैदिकः इति रूपं तत्र सिद्धं भवति। समीचीनं। ततः अनन्तरं तत्र एवं सूत्रे मूले तु सूत्रस्य विषये मूले तु एवम् अग्रेपि कश्चन विषयः उक्तः छिन्नप्ररूढत्वात् इति। कोऽर्थः? तदर्हति इति सिद्धे आभीक्षण्ये एव नियमार्थमिदं सूत्रं व्याख्यातः अग्रे कथयति। परन्तु प्रकृते यदुक्तं किं प्ररूढत्वात् अस्य कः अर्थः इति चेत् न छिन्नत्वेन वर्धते। यावत् तस्य कर्तनं क्रियते तावदेव अधिकं तस्य वर्धनं जायते इति भावः। यावत् तस्य कर्तनं कुर्मः तावदेव तस्य वर्धनं भवति। तस्य आरोग्याय नाम वर्धनपरकदृष्ट्या कथयामः यदि तस्य इतोपि अभिवृद्धिः भवति। एवं खलु। वेतसः नाम तत्र वंशस्य एव एकः भेदविशेषः भवति वेतस इति। तत्र वंशस्य काचिद् कृशा प्रजातिः इति वक्तुं वयं शक्नुमः। वंशस्य काचित् कृशा प्रजातिः भवति, तस्याः कृते वयं कथयामः एवं रीत्या। समीचीनम्। अग्रे यद्यपि मूले तु तत्र अग्रे गणसूत्रं वर्तते, परन्तु गणसूत्रस्य उपस्थापनात् पूर्वं किञ्चन अत्र कथ्यमानं वर्तते। तत्र व्याख्यात्रा तेन किम् उच्यमानं वर्तते तद् एकवारं वयं पश्यामः। किं कथयति चेत् तदर्हति इत्येव सिद्धे नाम तदर्हति इत्यनेन एव सिद्धिः भवितुम् अर्हति स्म खलु। कथयति आभीक्ष्ण्ये एव इति नियमार्थमिदं सूत्रं। नाम तदर्हति इत्यनेन सिद्धे, परन्तु आभीक्ष्ण्यार्थे एव इदं नियमार्थमिदं सूत्रम् अत्र कृतं भवति इति कथयति। वस्तुतस्तु नित्यमिति नाभीक्ष्ण्यार्थकं प्रत्ययार्थकोटिप्रविष्टं नाम आभीक्ष्ण्यार्थकं नास्ति। कीदृशम् आभीक्ष्ण्यार्थकं नास्ति? प्रत्ययार्थकोटिप्रविष्टं प्रत्ययार्थकोटिप्रविष्टम् आभीक्ष्ण्यार्थकं नित्यग्रहणं वस्तुतः नास्ति। किन्तु कथयति अपाक्षिकार्थकं नाम विकल्पनिवृत्त्यर्थम् अपाक्षिकार्थकं समर्थानां प्रथमाद्वा इति वाग्रहणानुवृत्तिनिवृत्त्यर्थम् इति अभिप्रेत्य विग्रहवाक्यस्यापि लोके दर्शनात् नित्यग्रहणं न कर्तव्यम् इत्युक्तं भाष्ये। नाम अस्मिन् सूत्रे नित्यग्रहणस्य अपेक्षा नास्ति इति भाष्यकारेण प्रतिपादितं वर्तते। सम्यक् कथयति। एवञ्च छेदादिभ्यः इति पाक्षिकप्रत्ययस्य तदर्हति इत्येव सिद्धत्वात्
सूत्रम् एव इदं नारब्धव्यम् इति फलति। नाम भाष्यकारेण इदमुक्तं वर्तते, यत् नित्यग्रहणं न कर्तव्यं, तर्हि नित्यग्रहणं न कर्तव्यं यदि तर्हि पाक्षिकप्रत्ययस्य तु तदर्हति इत्यनेनैव सिद्धिर्जायते इति कृत्वा इदं सूत्रं नारब्धव्यम् इति अस्य प्रत्याख्यान दृष्टिः एव भाष्ये दृश्यमाना वर्तते। अतः इदं सूत्रं यदि न क्रियते चेदपि हानिर्नास्ति इति तत्र भाष्यकारस्य मतं पुरस्कृत्य उक्तवान् व्याख्याता। यद्यपि मूले एषा चर्चा न कृता वर्तते, व्याख्यात्रा अस्माकं कृते इदं प्रकृते उक्तम्। समीचीनम्। ततः अग्रे अत्र एकं गणसूत्रं वर्तते। तच्च गणसूत्रम् एवं वर्तते। कथं? विरागविरङ्गञ्च इति। समीचीनं। कथयति गणसूत्रमिदं विरागविरङ्गञ्च इत्येवं रीत्या तत् सूत्रं पठ्यते। तत्र गणपाठे अपि एवमेव तस्य पाठः दृश्यते। कथयति? उक्ते अर्थे, एवं खलु? कः अर्थः उक्तः? तदर्हति इति खलु? विरागशब्दः विरङ्गादेशं लभते इत्यर्थः। सम्यक्। तर्हि कथम् अस्य विग्रहः? विरागं नित्यम् अर्हति इति तद् मूले एव पश्यन्तु। विरागं नित्यम् अर्हति इति वैरङ्गिकः इति। सम्यक्। तर्हि विराग इत्यस्य शब्दस्य स्थाने विरङ्ग इति आदेशः भवति। अपि च आर्हीयष्ठक् अर्थात् आर्हातुगोपुच्छसङ्ख्यापरिमाणाठक् इत्यनेन सूत्रेण ठक् इति प्रत्ययः अपि अत्र भवति। अतः विराग ठक्। समीचीनं। ततः प्रकृते विरागशब्दस्य विरङ्ग इति आदेशः, विरङ्ग ठक्, ठस्य इकादेशः, विरङ्ग इक आदिवृद्धिः, वैरङ्ग इक यस्य चित्तेन अकारलोपः, वैरङ्ग इक वैरङ्गिक सुप्रत्ययः सस्य ऋत्वविसर्गे सति वैरङ्गिकः इति रूपं सिद्धं भवति। समीचीनम्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। ततः इदानीम् अग्रिमं सूत्रमत्र आरभ्यते। अग्रिमं च सूत्रं भवति एवं। कथं? शीर्षच्छेदाद्यच्च एवं रीत्या। सम्यक्। अस्य सूत्रस्य पदविभागं कुर्मः। शीर्षच्छेदात् इति एकं पदं वर्तते। अत्र पञ्चम्यन्तं, पञ्चमी विभक्तेः एकवचनान्तम् इदं पदं भवति। शीर्षच्छेदात् यत् इति द्वितीयं पदं भवति। समीचीनं। च इति तृतीयं पदं भवति। समीचीनं। प्रकृते तत्र तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्येतेषां पदानाम् अनुवर्तनं भवति। सम्यक्। मूले तावत् साक्षात् उदाहरणं दत्तं, व्याख्याता कथयन्नस्ति किमपि पश्यामः। चात् आर्हीयष्ठक् नाम चकारग्रहणसामर्थ्यात् आर्हीयः ठक् प्रत्ययः अपि अत्र भवति इति भावः। सम्यक्। सूत्रार्थः कः इति चेत् शीर्षच्छेद इति शब्दात् द्वितीयान्तात् नित्यम् अर्हति इत्यस्मिन् अर्थे, तदेव नाम आभीक्ष्ण्यार्थे यत् इति प्रत्ययः भवति, अपि च पक्षे ठग् अपि भवति। ठग् इत्युक्तं खलु? समीचीनम्। इति सूत्रार्थः अस्य ज्ञातव्यः। व्याख्याता अग्रे किं कथयन्नस्ति तत् पश्यामः। कथयति? ननु शीर्षंश्छन्दसि इति छन्दस्येव शिरसः शीर्षादेशविधानात् कथमिह शीर्षादेशः इत्यतः आह। एवं खलु? शीर्षंश्छन्दसि इत्यत्र उच्यते किल? नाम
छन्दसि नाम वैदिके विषये गम्यमाने एव, वेदविषये गम्यमाने एव तत्र शिरस् इत्यस्य शब्दस्य स्थाने शीर्ष इति आदेशः भवति, एवं खलु? तर्हि कथम् इह शीर्षादेशः भवितुमर्हति लोके अपि, एवं खलु? इत्यतः यट्ठकोरिति मूले पश्यन्तु, यट्ठकोः संनियोगेन शिरसः शीर्षभावः निपात्यते इति। प्रकृते शीर्षच्छेदाद्यच्च, प्रकृते यट्ठकोः संनियोगेन नाम यत् प्रत्ययः ठक् प्रत्ययः च यदा भवति परतः तदा शीर्ष इति आदेशः अपि निपात्यते एतेन सूत्रेण इति भावः। उदाहरणं शिरश्छेदं नित्यम् अर्हति, शीर्षच्छेद्यः शैर्षच्छेदिकः इति रूपद्वयं भवति। यतः पक्षे शीर्षच्छेद्यः, ठकः पक्षे शैर्षच्छेदिकः इति रूपं भवति, एवं खलु? तत्र रूपमूले यद्यपि रूपसिद्धिः आदौ उक्ता, सिद्धान्तः पश्चात् कथितः वर्तते, अतः रूपसिद्धिं वयम् अधुना साधयामः। शिरश्छेदं नित्यम् अर्हति इत्यस्मिन् अर्थे शिरस् इत्यस्मात् शब्दात् नैव शिरस् इति न, तत्र शिरश्छेद इत्यस्मात् शब्दात् द्वितीयान्तात् शीर्षच्छेदाद्यच्च इत्यनेन सूत्रेण यत् इति प्रत्ययः भवति। शिरस् इत्यस्य स्थाने शीर्ष इति आदेशः च निपात्यते, अतः शीर्षच्छेदय मध्ये तुगागमः तु भवत्येव, शीर्षच्छेदय। शीर्षच्छेद इत्यत्र यः अकारः वर्तते तस्य अकारस्य लोपः भवति, शीर्षच्छेद्य शीर्षच्छेद्य, ततः सुप्रत्ययः सस्य ऋत्वविसर्गे सति शीर्षच्छेद्यः इति रूपं सिद्धं भवति। समीचीनं। पक्षे तत्र ठकः पक्षे तत्र तदेव शिरश्छेद इति शब्दात् ठक् प्रकृतसूत्रेण ठकः संनियोगेन शीर्ष इति आदेशश्च निपात्यते। शीर्षच्छेद ठक इकादेशः आदिवृद्धिः, शैर्षच्छेद इक दकारोत्तरवर्तिनः अकारस्य लोपः, शैर्षच्छेद इक शैर्षच्छेदिक, ततः सुप्रत्ययः सस्य ऋत्वविसर्गे सति शैर्षच्छेदिकः इति रूपं सिद्धं भवति। समीचीनम्। इति अयं विशेषः एतत् सूत्रगतः भवति। अधुना अग्रिमं सूत्रं पश्यामः। अग्रिमं सूत्रं वर्तते एवं: दण्डादिभ्यः इति। तत्र सूत्रे एकं पदं वर्तते, दण्डादिभ्यः इति। दण्ड आदिः येषां ते दण्डादयः, तेभ्यः दण्डादिभ्यः। तत्र शीर्षच्छेदाद्यच्च इत्यस्मात् सूत्रात् यत् इत्यनुवर्तते इति कथयिष्यति अग्रे, परन्तु प्रकृते तदर्हति इत्यपि अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इत्येतत् सर्वम् अनुवर्तते। के शब्दाः दण्डादिगणे पठिताः सन्ति इति चेत् दण्ड, मुसुल, मधुपर्क, कषा, अर्घ, मेघ, मेधा, सुवर्ण, उदक, वध, युग, गुहा, भाग, इभ, भङ्ग इत्येते शब्दाः दण्डादिगणे वर्तन्ते पठिताः। समीचीनम्। कथयति व्याख्याता: यदित्यनुवर्तते तदाह यत् स्यात्। मूले पश्यन्तु, एभ्यः यत् स्यात्, एभ्यः यत् इति प्रत्ययः भवति। कस्मिन् अर्थे? तदर्हति इत्यस्मिन् अर्थे। समीचीनं। ततः अग्रे कथयन्नस्ति व्याख्याता: दण्डादिभ्यः यः इति त्वपपाठः। नाम क्वचिदस्य सूत्रस्य एवमपि पाठः दृश्यते। कथं? दण्डादिभ्यः यः इति। दण्डादिभ्यो यत् इत्यपि क्वचित् पाठः दृश्यते। परन्तु एषः कथयति दण्डादिभ्यो यः इति यः पाठः दृश्यते सः तु पाठः अपपाठः, सः पाठः न युज्यते इति।
कथयति अचो यत् इति सूत्रभाष्ये तथैव दर्शनात् नाम अचो यत् इति सूत्रभाष्ये दण्डादिभ्यः इति दृश्यते पाठः अतः एवं खलु। अग्रे कथयति अर्घ्य इति उदाह्रियते अर्घ्यः इति अस्ति खलु उदाहरणं तत्र विग्रहः कथम् अर्घ्यम् अर्हति एवं खलु अर्घ्य इत्यस्मात् अर्घ्यम् अर्हति इति न अर्घम् अर्हति इति अर्घशब्दात् यति सति तदेव अलोपः भवति अर्घ्य अर्घ्य सु अं पूर्वरूपं च विधाय अर्घ्यम् इति रूपं प्राप्नुमः। कथयति मूल्यं पूजाविधिः वार्हति इत्यर्थः इति नाम अस्य अर्थः कस्य अर्घ्यम् इत्यस्य कः अर्थः मूल्यं पूजाविधिं वा अर्हति इति अर्थो भवति। कथयति मूल्यं पूजाविधौ अर्घः इत्यमरः तत्र कोशप्रामाण्यमपि दत्तवान्। ततः पूर्वम् अन्यदपि उदाहरणमस्ति मूले किं दण्डम् अर्हति इति दण्ड्यः दण्डशब्दात् यति सति दण्ड य अलोपः दण्ड य दण्ड्य सुप्रत्ययः सस्य ऋत्वविसर्गे सति दण्ड्यः इति सिद्ध्यति। सम्यक्। ततः वध्यः वधम् अर्हति इत्यर्थः व्याख्याता कथयति वधशब्दात् यत् प्रत्ययः वध य अकारलोपः वध य वध्य सुप्रत्ययः सस्य ऋत्वविसर्गे सति वध्यः इति सिद्ध्यति। सम्यक्। एतावान् विशेषः अस्मिन् सूत्रे वर्तते। इदानीम् अग्रिमं सूत्रं प्रति गच्छामः। अग्रिमं सूत्रं वर्तते पात्रात् घणश्च इति। पात्रात् इति पञ्चम्यन्तं भवति घन् इति द्वितीयं पदं भवति प्रथमान्तं प्रथमाविभक्तेः एकवचनान्तं च इति अव्ययपदं भवति। एवं किल प्रकृतसूत्रं प्रति तदर्हति इत्यनुवर्तते प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इत्येतच्च सर्वम् अनुवर्तते। सूत्रस्य अर्थः कः इति चेत् मूले तु एतावदेव उच्यते चाद्यच्च नाम चकारात् यत् प्रत्ययोऽपि भवति इत्यर्थः। कथयति अग्रे मूले एव तदर्हति इत्यर्थे नाम पात्रम् अर्हति इत्यस्मिन् अर्थे पात्र इत्यस्मात् शब्दात् घन् प्रत्ययः यत् प्रत्ययश्च भवति इत्यर्थः। कथयति व्याख्याता पात्र्यः पात्र्यः इति पात्रम् अर्हति इत्यर्थः। तर्हि पात्र इति द्वितीयान्तात् यत् प्रत्ययः पात्र इत्यत्र अन्ते यः अकारः तस्य लोपः पातृय पात्र्य इति रूपं यत् प्रत्यये पक्षे सिद्ध्यति। घन् प्रत्यये पक्षे तु आयनेयीनीयः फडगजगां प्रत्ययादिनाम् इत्यनेन छ स्थाने यादेशः भवति नैव घ स्थाने यादेशः भवति पात्र य पुनः अलोपः पातृय पात्र्य सुप्रत्ययः सस्य ऋत्वविसर्गे सति पात्र्यः इति रूपं सिद्धं भवति इति एतावान् विशेषः एतत् सूत्रगतः भवति। अग्रे सूत्रं वर्तते दक्षिणाच्छ इति। सम्यक्। प्रकृते दक्षिणात् एवं खलु पात्रात् घश्च नैव क्षन्तव्यः समग्रं सूत्रं तु एवं वर्तते कडङ्करदक्षिणाच्छ एवं रीत्या प्रकृते कडङ्करदक्षिणात् इति पञ्चम्यन्तं पदं भवति छ इति लुप्तप्रथमाकं पदं भवति च इति अव्ययपदं भवति। तत्र प्रकृते कडङ्करश्च दक्षिणा च कडङ्करदक्षिणं समाहारद्वन्द्वः भवति तस्मात् कडङ्करदक्षिणात् प्रकृते तदर्हति इत्यनुवर्तते प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा एते च अधिकाराः अत्र लभ्यन्ते। सम्यक्। ततः किं कथ्यते कथयति व्याख्यातारं पश्यन्तु। आदौ मूले पश्यन्तु चाद्यत् नाम चकारात् प्रकृते यत् प्रत्ययोऽपि स्वीक्रियते नाम कडङ्कर अपि च दक्षिण इति आभ्यां शब्दाभ्यां तदर्हति इत्यस्मिन् अर्थे च प्रत्ययः भवति इति सूत्रस्य अर्थः। परन्तु तत्र कथयन्नस्ति पश्यन्तु मूले पश्यन्तु चाद्यत् इतः परं पूर्णविरामः स्थापनीयः
नाम चकारात् यत् प्रत्ययः स्वीक्रियते इति भावः। सम्यक्। तदनन्तरं कडङ्करोति इति विग्रहे अतः एव निपातनात् खच् इति वदति। कडङ्करोति इत्यस्मिन् विग्रहे तत्र कड इति उपपदे कृ धातोः निपातनवशात् खच् प्रत्ययः भवति इति भावः। तत्र कथयति अग्रे कडमदे व्याख्यातारं पश्यन्तु। नाम कडङ्कर इत्यस्य शब्दस्य रूपसिद्धिं बोधयन् अस्ति, तावदेव। कथयति कडमदे कडनं कडो मदः। नाम तत्र कडनं नाम कडनम् अथवा कडः मदः भवति। सम्यक्। कथयति घञर्थे कविधानं। घञर्थे कप्रत्ययः वर्तते। क्व कडः इत्यत्र। तर्हि ककारः चेत् तस्य ककारस्य इति संज्ञा भवति, अकारः एव विशिष्यते। कडशब्दः सिद्धः भवति कडमदेति धातोः। कथयति खज् इति। कथयति तथा च नाम खच् निपात्यते। नाम कड इति द्वितीयान्ते उपपदे कृ धातोः खच् प्रत्ययः भवति, तस्य अ अवशिष्यते। कड् कृ अ। एवं खलु। ततः तत्र धातोः गुणः अपि भवति। किञ्च कथयति खज् इति। खचि सति कथयति तथा च खित्यनव्ययस्य खिति अनव्ययस्य इति मुम् इति भावः। नाम खित्यनव्ययस्य इत्यनेन सूत्रेण मुमागमः भवति। तच्च अस्माभिः कृदन्तेषु अग्रे पठिष्यते, कृत्सु पठिष्यते। अतः का स्थितिः जायते? कड म कर, मकारस्य अनुस्वारः परसवर्णश्च, कडङ्कर इति सिद्धिः जायते। कडङ्करशब्दः एवं सिद्ध्यति इति भावः। निपातनात् तत्र खच् प्रत्ययः उच्यते। एवं खलु कडङ्कर दक्षिणात् छच इति सूत्रे निपातनवशादेव प्रकृते खच् प्रत्ययः तस्य मुमागमश्च भवति इति। कडशब्दस्य मुमागमः च भवति इति। सम्यक्। खचि परतः। अस्तु, तर्हि उदाहरणं किमस्ति? अग्रे व्याख्याता किं कथयति? कडङ्करञ्च दक्षिणाचेति समाहारद्वन्द्वात् पञ्चमी। तत्तु अस्माभिः पूर्वं प्रतिपादितमेव। उदाहरणं किमस्ति? कडङ्करं माषं कडङ्करं माषमुद्गादिकाष्ठम् अर्हति इति कडङ्करीयो गौः इति। एवं खलु। तत्र उदाहरणस्य अर्थः कः? तत्र मुद्गान्नं भवति, माषान्नं च भवति, मुद्गं भवति, धान्यं मुद्गधान्यं भवति, माषधान्यं च भवति। तत्र तेषां तृणेभ्यः पृथक्करणाय एवं खलु। तत्र पृथक्तया बुसं यद् अवशिष्टं भवति, एवं खलु। तत् बुसस्य सम्प्राप्तिं कर्तुम् अर्हति अयं गौः। माषबुसादिकाष्ठम् अर्हति। बुसादिकाष्ठं नाम माषतृणानि भवन्ति खलु, ते अत्र विवक्षिताः वर्तन्ते इति। बुस तद् मुद्गानां च बुसम् अथवा तृणानि यानि भवन्ति खलु, तानि अत्र काष्ठशब्देन विवक्षितानि सन्ति इति अवगन्तव्यम्। बुसम् इत्युच्यते, हिन्दीभाषायां भूसा इति कथयन्ति। तद् सेवन्ते, तस्य खादनम् अपि कुर्वन्ति गावः, पशवः वा। एवं खलु। तेषां काष्ठं तु प्रायः तस्य नाम तदेव तृणभागः यः अवशिष्टः भवति तस्य कृते एव इदं काष्ठव्यवहारः अयं कृतः वर्तते इति चिन्तयामि। अन्यथा माषमुद्गादीनां काष्ठं तु न खलु सम्भवति। तेषां तु तृणसदृशाः, यथा गोधूमस्य तृणभागः अवशिष्टः भवति, तद्वदेव एतेषामपि तृणभागः अवशिष्टः भवति। तस्य च पशवः सेवनं कुर्वन्ति इति भावः अत्र अस्ति। काष्ठशब्दः बुसार्थे प्रायः अत्र प्रयुक्तः वर्तते इति चिन्तयामि।
अतः कडङ्कर्यो गौः, तत्र कडङ्कर इत्यस्मात् शब्दात् द्वितीयान्तात् छ प्रत्यये पक्षे तस्य इयादेशे च सति कडङ्करीय इति शब्दः सिद्धः भवति। सुप्रत्ययः कडङ्करीयः इति रूपं सिद्धं भवति। सन्धिवशात् उत्वं जायते। कडङ्कर्यो गौः। यत् प्रत्ययपक्षे तु कडङ्कर्यः इति भवति। एवं खलु। कडङ्कर्य अलोपः भवति। कडङ्कर्य कडङ्कर्य सुप्रत्ययः सस्य ऋत्वविसर्गे सति कडङ्कर्यः इति रूपं सिद्धं भवति। एवं खलु। ततः दक्षिणाशब्दात् दक्षिणाम् अर्हति इति दक्षिणीयः, दाक्षिण्यः इति च। दक्षिणां यः अर्हति, प्राप्नोति अथवा तद्योग्यः यः भवति सः दक्षिणीयः। तर्हि दक्षिणा इति शब्दात् छ प्रत्ययपक्षे दक्षिणा छ इयादेशः, ततः आलोपः दक्षिणीय इति रूपं सिद्धं भवति। यत् प्रत्ययपक्षे तु दक्षिणा य तदेव यस्य चैत्यनेन आलोपः भवति। दक्षिण य दक्षिण्य सुप्रत्ययः सस्य ऋत्वविसर्गे सति दक्षिण्यः इति रूपं सिद्धं भवति। एवं खलु। इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अग्रे सूत्रं वर्तते स्थालीबिलात् इति। तत्र सूत्रे एकमेव पदं वर्तते। स्थालीबिलात् पञ्चमी विभक्तेः एकवचनान्तं भवति। समीचीनम्। तत्र शीर्षच्छेदाद्यच्च इत्यस्मात् सूत्रात् यत् इत्यनुवर्तते। कडङ्कर्दक्षिणाच्छ च इत्यस्मात् सूत्रात् छ इत्यनुवर्तते। तदर्हति इति समग्रमपि सूत्रमनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् प्रत्ययः समर्थानां प्रथमाद् वा तद्धिताः इत्येते अधिकाराः अपि अत्र लभ्यन्ते। सम्यक्। सूत्रार्थः उच्यते। छयतौ अनुवर्तते व्याख्याता कथयति तदर्हति इति च। नाम स्थालीबिल इत्यस्मात् शब्दात् तदर्हति इत्यस्मिन् अर्थे तत्र छ प्रत्ययः यत् प्रत्ययश्च भवति इति भावः। सम्यक् उदाह्रियते। स्थालीबिलम् अर्हति, अर्हन्ति स्थालीबिलीयाः तण्डुलाः, स्थालीबिल्याः कोऽर्थः? पाकयोग्याः इत्यर्थः। एवं खलु। बिलशब्दः प्रकृते तद् स्थालीबिलशब्दः अत्र तदेव एकः पात्रविशेषः एव, महापात्रविशेषः एव। तत् अर्हति, अर्हन्ति ये इमे तण्डुलाः, ते तण्डुलाः स्थालीबिलीयाः इति भवन्ति अथवा स्थालीबिल्याः, अर्थात् पाकयोग्याः वर्तन्ते। नाम एतेषां पाकः कर्तुं शक्यते इति भावः। सम्यक्। एतावान् एव विशेषः अस्मिन् सूत्रे भवति। इदानीम् अन्तिमं सूत्रम् अस्य प्रकरणस्य अस्माभिः पठ्यते। तच्च एवं यज्ञर्त्विग्भ्यां घखयम् इति। प्रकृते यज्ञर्त्विग्भ्याम् इति एकं पदं पञ्चमी विभक्तेः द्विवचनान्तं पदं भवति। घखयुं इति प्रथमा विभक्तेः द्विवचनान्तं पदं भवति। यज्ञश्च ऋत्विक् च, यज्ञ ऋत्विजौ ताभ्यां यज्ञ ऋत्विग्भ्याम् इतरेतरयोगद्वन्द्वः भवति। घश्च खञ्च घखयुं इतरेतरयोगद्वन्द्वः अत्रापि भवति। तदर्हति इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद् वा एते अधिकाराः अत्र लभ्यन्ते, अनुवर्तन्ते। ततश्च प्रकृते तदेव द्वे प्रकृतिस्तः अथवा द्वौ शब्दौ परिगणितौ स्तः, द्वौ एव प्रत्ययौ स्तः। अतः यथासङ्ख्यमनुदेशसमानामिति नियमस्य प्राप्तिः भवति इति कृत्वा मूले कथयति। पश्यन्तु। यथासङ्ख्यं स्तः नाम यज्ञशब्दात् घ प्रत्ययः, ऋत्विक् शब्दात् च खञ् प्रत्ययः तदर्हति इत्यस्मिन् अर्थे द्वितीयान्तात्, तदपि समर्थव्यम्। कथयति मूले
यज्ञं ऋत्विजं वार्हति यज्ञियः आर्त्विजीनः यजमानः इति। एवं खलु। तर्हि पश्यन्तु, व्याख्याता कथयति यज्ञं ऋत्विजं वेति यज्ञम् अर्हति यज्ञियः। यज्ञशब्दात् खप् प्रत्ययः, तस्य इयादेशः। यज्ञ इय अलोपः, यज्ञ इय यज्ञिय सुप्रत्ययः सस्य ऋत्विसर्गे सति यज्ञियः इति रूपं सिद्ध्यति। सम्यक्। अग्रे कथयति ऋत्विजम् अर्हति आर्त्विजीन इत्यन्वयः। तर्हि ऋत्विज् इति शब्दात् तत्र तदेव खञ् प्रत्ययः, तस्य स्थाने ईनादेशः। ङित्वात् आदिवृद्धिः, ऋ स्थाने आर् इति वृद्धिः, रपरस्य उरुणरपरः इति सूत्र साहाय्येन। अतः आर्त्विज् ईन आर्त्विजीन सुप्रत्ययः सस्य ऋत्विसर्गे सति आर्त्विजीनः यजमानः इति। एवं खलु। इति एतदुदाहरणद्वयं भवति। अग्रे वार्तिकं वर्तते। प्रकरणस्यास्य अन्तिमं वार्तिकं यज्ञर्त्विग्भ्यां तत्कर्मार्हतीत्युपसङ्ख्यानम् इति। कथयति तत्र वार्तिकस्य पदच्छेदं पश्यामः। यज्ञर्त्विग्भ्यां पञ्चम्यन्तं वर्तते, तत्कर्म प्रथमान्तं वर्तते, तस्य कर्म तत्कर्म, अथवा तच्चैतत्कर्म तत्कर्म, एवं किल। अर्हति अथवा तत्कर्म इति पृथक् पृथक्तया अपि स्वीकर्तुं शक्यते। द्वितीयान्तम् अर्हति क्रियापदं भवति। इत्युपसङ्ख्यानं नाम इति वचनस्य अत्र इति वचनम् अत्र कर्तव्यम् इति भावः। सम्यक्। तत्र कथयति यज्ञकर्म अर्हति इत्यर्थे, नाम वार्तिकस्य अर्थं कथयन् अस्ति। यज्ञकर्म अर्हति इत्यर्थे यज्ञशब्दात् ऋत्विक्कर्मार्हति इत्यर्थे, नाम यज्ञकर्म अर्हति इत्यस्मिन् अर्थे यज्ञशब्दात् ऋत्विक्कर्म अर्हति इत्यस्मिन् अर्थे ऋत्विक् शब्दात् यथासङ्ख्यं घखयोः उपसङ्ख्यानमित्यर्थः इति। एवं खलु। तत्र उदाहरति यज्ञो देशः, यज्ञानुष्ठानम् अर्हति इत्यर्थः, नाम अयं देशः, नाम अयं स्थानविशेषः यज्ञानुष्ठानम् अर्हति, यज्ञानुष्ठानाय योग्यः वर्तते इति भावः। एवं किल। अतः अयं यज्ञः देशः वर्तते। यज्ञशब्दात् खप् प्रत्ययः तत्कर्म अर्हति इत्यस्मिन् अर्थे। एवं खलु। अग्रे कथयति आर्त्विजीन ऋत्विक् इति मूले आर्त्विजीनः ऋत्विक् कथयति ऋत्विक् कर्तव्यं कर्म अर्हति इत्यर्थः। नाम ऋत्विक् कर्म यद् वर्तते तत् अर्हति, तत् कर्तुं योग्यः वर्तते इत्यस्मिन् अर्थे अत्र खञ् प्रत्ययः भवति। सम्यक्। कथयति यद्यपि ऋत्विक् शब्दयोः तत्कर्मणि लक्षणया सिद्ध्यति, नैव यद्यपि यज्ञर्त्विक् शब्दयोः, एवं खलु। तत्र शब्दद्वयस्य तत्र इकारस्य मात्रा मम ग्रन्थे नास्ति, भवन्तः अपि योजयन्तु यदि तत्र किञ्चित् दोषः अस्ति तर्हि। अस्तु, पुनः पठामि। यद्यपि यज्ञर्त्विक् शब्दयोः, नाम यज्ञशब्दः ऋत्विक् शब्दश्च यः वर्तते तत्कर्मणि लक्षणया सिद्ध्यति, तत्कर्मणि लक्षणया एव सिद्धिर्जायते, तथाप्यत्र प्रकरणे मुख्यार्थेभ्यः एव प्रत्ययः इति ज्ञापनार्थमिदं। नाम मुख्यार्थेभ्यः एव यज्ञ इति यज्ञ इत्यस्य शब्दस्य मुख्यार्थः यः, ऋत्विक् शब्दस्य च यः मुख्यार्थः, तेभ्यः एव प्रत्ययविधानम् इति ज्ञापनाय इदं वार्तिकम् उच्यते इति भावः। समीचीनम्। अग्रे कथयति ठगादीनां द्वादशानामिति। मूले पश्यन्तु। इत्यार्ह्याणां ठगादीनां द्वादशानां पूर्णः अवधिः, नाम तेषां सीमा अयं सम्पूर्णः समग्रः समाप्तः इति। केषाम् आर्ह्याणां ठगादीनाम्, आर्हादौ पुच्छसङ्ख्यापरिमाणा ठक्, ततः आरभ्य द्वादशप्रत्ययाः ये
आर्हीयाणां द्वादशानां नाम द्वादशानाम् अर्थानाम् इत्यर्थः। पश्यन्तु व्याख्यातारं पश्यन्तु। प्राग्वतेः इत्यतः आरभ्य प्राग्वतेष्ठिङ् इति खलु, तेन क्रीतमित्यतः प्राक् त्रयोदशप्रत्ययाः अनुक्रान्ताः। आमां, प्रत्ययाः 13 सन्ति, ठञः आरभ्य तेन क्रीतमेतावत् पर्यन्तं। तत्र प्राग्वतेः इति ठञं विना आर्हात् इत्यादिविहितानां ठगादीनां द्वादशानां विधिः पूर्णः इत्यर्थः। आम्, प्रत्ययाः अत्र उच्यन्ते, अर्थास्तु सन्ति एव बहवः, प्रत्ययाः अत्र उच्यन्ते, नाम द्वादशप्रत्ययानाम् अयम् अवधिः पूर्णः, अयं सीमा समाप्तः, अथवा एषा सीमा समाप्ता इति भावः। कथयति अग्रे, इति तद्धितेषु प्राग्वतीये, नाम तदेव ठञधिकारे, आर्ह्याणां ठगादीनां द्वादशानां पूर्णः अवधिः इति आर्ह्यप्रकरणं च सम्पन्नम्। सम्यक्। एवञ्च अयम् एतत् वार्तिकगतः विशेषः अपि सम्पन्नः, इदं प्रकरणमपि सम्पन्नम्। एवञ्च तद्धितेषु ठञधिकारे आर्ह्यप्रकरणस्यास्य च 13 पाठः अपि सम्पन्नः। अग्रिम ठञधिकारे एव अग्रे कालाधिकारप्रकरणमादाय पुनः उपस्थिताः भवामः। तावता नमः सर्वेभ्यः श्रोतृभ्यः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।